अथैकचत्वारिंशोऽध्यायः। स्वधा की उत्पत्ति आदि का वर्णन। नारायण उवाच शृणु नारद वक्ष्यामि स्वदोपाख्यानमुत्तमम्। पितॄणां वे तृप्तिकरं श्राद्धानां फलवर्धनम्। सृष्टेरादौ पितृगणान् ससर्ज जगतां विधिः। चतुरो वे मूर्तिमत्तस्त्रिंश्च तेजः स्वरूपिणः। सप्तदृष्ट्वा पितृगणान् सिद्धिरूपान् मनोहरान्। आहारं ससृजे तेषां श्राद्धतर्पणपूर्वकम्। स्नानं तर्पणपर्यन्तं श्राद्धान्तं देवपूजनम्। आवनिकं च त्रिसन्ध्यान्तं विप्राणां च श्रुतौ श्रुतम्। नित्यं न कुर्याद् विप्रस्त्री सन्ध्यं श्राद्ध तर्पणम्। बलिं वेद ध्वनिं सोऽपि विषहीनो यथोरगः। नित्यं न कुर्याद्यो विप्रस्त्री सन्ध्यं श्राद्ध तर्पणम्। बलिं वेद ध्वनिं सोऽपि विषहीनो यथोरगः। हरिसेवा विहीनश्च श्रीहरेर निवेद्य भोग। जन्मान्तं सूतकं तस्य न कर्मार्हः स नारद। ब्रह्मा श्राद्धादिकं सृष्ट्वा जगाम पितृहेतवे। न प्राप्नुवन्ति पितरो ददति ब्राह्मणादयः। सर्वे प्रजग्मुक्षुदिता विषण्णा ब्रह्मणः सभा। सर्वे निवेदनं चक्रुस्तमेव जगतां विधिम्। ब्रह्मा च मानसीं कन्यां ससृजेतां मनोहरां। रूपयौवनसम्पन्नां शरच्चन्द्र समप्रभां। विद्यावतीं गुणवतीमपि रूपवतीं सतीं। श्वेतचम्पकवर्णाभां रत्नभूषणभूषितां। विशुद्धां प्रकृतेरंशां सस्मितां वरदां शुभां। स्वधाभिधानां सुदतीं लक्ष्मीं लक्षणसंयुतां। शतपद्मापदन्यस्तपादपद्मं च बिभ्रतीं। पत्नीं पितॄणां पद्मास्यां पद्मजां पद्मलोचनां। पितृभ्यस्तां ददौ कन्यां तुष्टेभ्यस्तुष्टिरूपिणीं। ब्राह्मणानां चोपदेशं चक्रे वे गोपनीयकम्। स्वधान्तं मन्त्रमुच्चार्य पितृभ्यो देहि चेति च। क्रमेण तेन विप्राश्च पित्रे दानं ददुः पुरा। स्वाहा शस्ता देवदाने पितृदाने स्वधावरा। सर्वत्र दक्षिणा सस्ता हतो यज्ञस्त्वदक्षिणः। पितरो देवता विप्रा मुनयो मानवास्तथा। पूजां चक्रुः स्वधां सान्तां तुष्टाव परमादरम्। देवादयश्च सन्तुष्टा परिपूर्णमनोरथा। विप्रादयश्च पितरः स्वधा देवी वरेण च। इत्येवं कथितं सर्वं स्वदोपाख्यानमुत्तमम्। सर्वे सा वै तुष्टिकरं किं भूयः श्रोतुमिच्छसि। नारद उवाच स्वधा पूजा विधानं च ध्यानं स्तोत्रं महामुने। श्रोतुमिच्छामि यत्नेन वद वेदविदाम्बर। नारायण उवाच तद्ध्यानं स्तवनं ब्रह्मन् वेदोक्तं सर्वसम्मतम्। सर्वं जानासि वक्ष्ये वे ज्ञातुमिच्छसि वृद्धये। शरत्कृष्णत्रयोदश्यां मघायां श्राद्धवासरे। स्वधां सम्पूज्य यत्नेन ततः श्राद्धं समाचरे। स्वधाम्नाभ्यर्चयो विप्र श्राद्धं कुर्यादहं मतिः। न भवेत् फलं भाक् सत्यं श्राद्धतर्पणयोस्तथा। ब्रह्मणो मानसीं कन्यां शश्वत्सु स्थिरयौवना। पूज्यां पितॄणां देवानां फलदां भजे। इति ध्यात्वा घटे रम्ये शालग्रामेऽथवा शुभे। दद्यात्पाद्यादिकं तस्यै मूले नेति श्रुतौ श्रुतम्। ॐ ह्रीं श्रीं क्लीं स्वधा दिव्यै स्वाहेति च महामनुं समुच्चार्य च सम्पूज्य स्तुत्वा तां प्रणमेद्विजः। स्तोत्रं शृणुमुनिश्रेष्ठ ब्रह्मपुत्र विशारद। सर्ववाञ्छाप्रदं नॄणां ब्रह्मणा यत्कृतं पुरा। ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः। मुच्यते सर्वपापेभ्यो वाजये फल लभेत्। वाजपेय फल लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत्। श्राद्धस्य फलमाप्नोति बलेश्च तर्पणस्य च। श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः। लभेत् श्राद्धश्रद्धा शतानां च न पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः। प्रियां विनीतां च लभेत् साध्वीं पुत्रं गुणान्वितां। पितॄणां प्राणतुल्यात्वं द्विजजीवनरूपिणी। श्राद्धाधिष्ठातृदेवी च श्राद्धादीनां फलप्रदा। बाहिरमन्मनसो गच्छ पितॄणां तुष्टिहेतवे। सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे। नित्या नित्यस्वरूपासि गुणरूपासि सुब्रते। आविर्भावस्थिरो भावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधात्वं दक्षिणा तथा। निरूपिताश्चतुर्वेदे षट्प्रशस्ताश्च कर्मिणा। पुरासिस्त्वं स्वधा गोपी गोलोके राधे
राधिका सखी धृतास्वोरसि कृष्णेन यतस्तेन स्वधा स्मृता ध्वस्ता त्वं राधिका शापाद् गोलोकाद्विश्वमागता कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने कृष्णालिङ्गन पुण्येन भूता मे मानसी सुता तृप्ता सुरते तेन चतुर्णां स्वामिनां प्रिया स्वाहा सा सुन्दरी गोपी पुरासिद्राधिका सखी रतौ स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता कृष्णेन सार्धं सुचिरं वसन्ते रासमण्डले प्रमत्ता सुरते श्लिष्टा दृष्टा साराधया पुरा तस्या शापेन सा ध्वस्ता गोलोकाद्विश्वमागता कृष्णालिङ्गन पुण्येन समबुद्ध्वनिकामिनी पवित्ररूपा परमा देवाद्यैर्वन्दिता नृभिः यन्नामोच्चारणेनैव नरो मुच्येत पातका या सुशीलाविदा गोपी पुरासिद्राधिका सखी उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः ध्वस्ता सा च तच्छापाद् गोलोकाद्विश्वमागता कृष्णालिङ्गन पुण्येन सा बभूव च दक्षिणा सा प्रेयसी रतो दक्षा प्रशस्ता सर्वकर्मसु उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता गोप्यो बभूवस्तिस्रो वै स्वधा स्वाहा च दक्षिणा कर्मिणां कर्म पूर्णार्थं पुरा चैवेश्वरेच्छया इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके च संसदि तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः तदा पितृभ्यः प्रददौ तामेव कमलाननाम् तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षितः तदा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः सस्नातः सर्वतीर्थेषु वेदपाठफलं लभे जय जय श्री ब्रह्म वैवर्तमः पुराणे प्रकृतिखण्डे नारद नारायण संवादे स्वदोपाख्याने स्वदोत्पत्ति तत्पूजादिकं नामेकचत्वारिंशोत्सवः श्रीपुराणपुरुषोत्तमार्पणमस्तु अथ द्विचत्वारिंशोऽध्यायः। दक्षिणा का उपाख्यान, यज्ञकृत दक्षिणा स्तोत्र का कथन। नारायण उवाच उक्तं स्वाहा स्वदाख्यानं प्रशस्तं मधुरं परम् वक्ष्यामि दक्षिणाख्यानं सावधानं निशामय गोपी सुशीला गोलोके पुरासित प्रेयसी हरे राधा प्रधाना सद्रीची धन्या मान्या मनोहरा अतीव सुन्दरी रामा सुभगा सुदती सती अतीव सुन्दरी रामा सुभगा सुदती सती विद्यावती गुणवती सती रूपवती तथा कलावती कोमलांगी कांता कमललोचना श्रोणी सुस्तनि श्यामा न्यग्रोध परिमण्डला ईषद्धास्य प्रसन्नास्य रत्नालङ्कारभूषिता श्वेतचम्पकवर्णाभा बिम्बोष्ठी मृगलोचना कामशास्त्र सुनिष्णाता कामिनी कलहंसगा भावानुरक्ता भावज्ञा कृष्णस्य प्रियभामिनी रसज्ञा रसिका रासे रासे सस्य रसोत्सुका उवास दक्षिणे क्रोडे राधायाः पुरतः पुरा सम्बभूवो नम्रमुखो भयेन मधुसूदनः दृष्ट्वा राधां च पुरतो गोपीनां प्रवरां परां मानिनीं रक्तवदनां रक्तपङ्कजलोचनां कोपेन कम्पिताङ्गीं च कोपनां कोपदर्शनां कोपेन निष्ठुरं वक्तुमुद्यतां स्फुरिताधराम् आगच्छन्तीं च वेगेन विज्ञाय तदनन्तरं विरोधभीतो भगवानन्तर्धानं जगामसः पलायन्तं च तं शान्तं सत्त्वाधारं सुविग्रहम् विलोक्य कम्पिता गोपी सुशीलान्तर्दधौ भिया विलोक्य सङ्कटं तत्र गोपीनां लक्षकोटयः बद्धाञ्जलिपुटा भीता भक्तिनम्रात्मकन्धरा रक्षे रक्षेत्युक्तवत्यो हे देवीति पुनः पुनः ययुर्भयेन शरणं तस्याः शरणपङ्कजे त्रिलक्षकोटयो गोपा सुदामादय एव च ययुर्भयेन शरणं तत्पादाब्जे च नारद पलायन्तं च कान्तं वे विज्ञाय परमेश्वरी पलायन्तीं सहचरीं सुशीलां च ससापसा अद्य प्रवृत्ति गोलोकं सा चोदायाति गोपिका सद्यो गमनमात्रेण भस्मसाच्च भविष्यति इत्येवमुक्त्वा तत्रैव देवदेवीश्वरी रुषा रासेश्वरी रासमध्ये रासे समचाजुहावः नालोक्या पुरतः कृष्णं राधां विरह कातरा युगकोटिसमं मेने क्षणं भेदेन सुव्रता हे कृष्ण हे प्राणनाथा गच्छ प्राणाधिकप्रिय प्राणाधिष्ठातृदेवेह प्राणायान्ति त्वया विना श्रीवर्गः पतिसौभाग्याद्वर्धते च दिने दिने सुश्री चेद्विभवो यस्मात्तं भजेद्धर्मतः सदा पतिर्बन्धुः कुलः स्त्रीणामधिदेवः सदा परं गतिः सम्पत्स्वरूपस्य सुखरूपश्च मूर्तिमान् धर्मदः सुखदः शाश्वत् प्रीतिदः शान्तिदः सदा सम्मानदो मानदश्च मान्यो वैमानमण्डलः सारात् सारतमः स्वामी बन्धूनां बन्धुवर्धनः न च भर्तृसमो बन्धुः सर्वबन्धुषु दृश्यते वर्णादेव वर्तायं पालनात् पतिरुच्यते शरीरे साच्च स स्वामी कामदः कान्त एव च बन्धुश्च सुखबन्धाच्च प्रीतिदानात् प्रियस्परः ऐश्वर्यदानादीशश्च प्राणे सात् प्राणनायकः प्रतिदानाच्च रमणा प्रियो नास्ति प्रियात् परः पुत्रस्तु स्वामिनः शुक्रात् जायते तेन स प्रियः
शतपुत्रात् परस्वामी कुलजानां प्रियः सदा असत्कुलप्रसूताया कान्तं विज्ञातुमक्षमा स्नानं च सर्वतीर्थेषु सर्वयज्ञेषु दीक्षणाम् प्रादक्षिण्यं पृथिव्याः सर्वाणि च तपांसि चिवे सर्वाण्येव व्रतादीनि महादानानि यानि च उपोषणानि पुण्यानि यान्यन्यानि च विश्वतः गुरुसेवा विप्रसेवा देवसेवादिकं च यत् स्वामिनः पादसेवायाः कलां नार्हन्ति षोडशीम् गुरुविप्रेष्टदेवेषु सर्वेभ्यश्च पतिर्गुरुः विद्यादाता यथा पुंसां कुलजानां तथा प्रियः पितृलक्षकोटीनां गोपानां च तथैव च ब्रह्माण्डानां संख्यानां तत्र स्थानां तथैव च रमादिगोपकान्तानाम् ईश्वरीयत्प्रसादतः अहं न जाने तं कान्तं श्रीस्वभावो दुरत्ययः इत्युक्त्वा राधिका कृष्णं तत्र दद्यो सुभक्तितः आरात् सम्प्राप्तं तेन विजहार च तत्र वै अथ सा दक्षिणा देवी ध्वस्ता गोलोकतो मुने सुचिरं च तपस्तप्त्वा विवेश कमलातनौ अथ देवादयः सर्वे यज्ञं कृत्वा सुदुष्करम् न लभन्ते फलं तेषां विषण्णा प्रययुर्विधिम् विधिर्निवेदनं श्रुत्वा देवादीनां जगत्पतिः दद्यौ सुचिन्तितो भक्त्या तत्प्रत्यादेशमापसः नारायणश्च भगवान् महालक्ष्म्याश्च देहतः मर्त्यलक्ष्मीं निष्कृत्य ब्रह्मणे दक्षिणां ददौ ब्रह्मा ददौ तां यज्ञाय पूर्णार्थं कर्मणां सताम् यज्ञः सम्पूज्य विधिवत्तां तुष्टावरमां मुदा काञ्चन वर्णाभां चन्द्रकोटिसमप्रभाम् अतीव कमनीयां च सुन्दरीं सुमनोहरां कमलास्यां कोमलाङ्गीं कमलायतलोचनाम् कमलासन सम्पूज्यां कमलाङ्ग समुद्भवां वह्निशुद्धां शुकाधानां बिम्बोष्ठीं सुदतीं सतीं बिभ्रतीं कबरीवारं मालती माल्यभूषितां शब्दास्य प्रसन्नास्यां रत्नभूषणभूषितां सुवेषाढ्यां च सुष्णातां मुनिमानसमोहिनीं कस्तूरी बिन्दुभिः सार्धं चन्दनैश्च सुगन्धिभिः सिन्दूरबिन्दूनात्यन्तं मस्तकादस्थलोज्ज्वलां सुप्रशस्तनितम्बाढ्यां बृहच्छ्रोणिपयोधनां कामदेवाधाररूपां कामबाणप्रपीडितां तां दृष्ट्वा रमणीयां च यज्ञो मूर्छामवापः पत्नीं तामेव जग्राह विधिबोधितमार्गतः दिव्यं वर्षशतं चैव तां गृहीत्वाथ निर्जने यज्ञो रेमे मुदा युक्तो रामया रमया सह गर्भं ददान सा देवी दिव्यं 12 वत्सरम् ततः शुशावपुत्रं च फलं वे सर्वकर्मणां कर्मणां फलदाता च दक्षिणां कर्मणां सता परिपूर्णे कर्मणि च तत्पुत्रः फलदायकः यज्ञो दक्षिणया सार्धं पुत्रेण च फलेन च कर्मणां फलदाता चेत्येवं वेद विदो विदुः यज्ञश्च दक्षिणां प्राप्य पुत्रं च फलदायकम् फलं ददौ च सर्वेभ्यः कर्मठेभ्यो यदा मुने तदा देवादयस्तुष्टा परिपूर्णा मनोरथः स्वस्थानं प्रययुः सर्वे धर्मवक्त्रादिदं श्रुतं कृत्वा कर्म च कर्ता तु तूर्णं दद्याच्च दक्षिणाम् तत्क्षणं फलमाप्नोति वेदेरुक्तमिदं मुने कर्ता कर्मणि पूर्णेऽपि तत्क्षणाद्यति दक्षिणाम् न दद्याद् ब्राह्मणेभ्यश्च देवेनाज्ञानतोऽथवा मुहूर्ते समतीते च द्विगुणा सा भवेत् ध्रुवम् एकरात्रे व्यतीते तु भवेद्र सगुणा च सा त्रिरात्रे वै दशगुणा सप्ताहे द्विगुणा ततः मासे लक्षगुणा प्रोक्ता ब्राह्मणानां च वर्धते संवत्सरे व्यतीते तु सा त्रिकोटिगुणा भवेत् कर्म तद्युज्यमानानां सर्वं वे निष्फलं स भवेत् च ब्रह्म स्वापहारी न कर्मार्हो शुचे नरः दरिद्रो व्याधियुक्तश्च तेन पापेन पातकी तद्गृहाद्याति लक्ष्मीश्च शापं दत्त्वा सुदारुणम् पितरो नैव गृह्णन्ति तद्दत्तं श्राद्धतर्पणम् एवं सुराश्च तत्पूजां तद्दत्तां पावकाहुतेम् दाता ददाति नो दानं गृहीता तन्न याचते उभौ तौ नरकं याते छिन्नरज्जुर्यथा घटः उभौ तौ नरकं यातश्छिन्नरज्जुर्यथा घटः नार्पयेद्यजमानश्चेद्याचितारं च दक्षिणा भवेद् ब्रह्म स्वापहारी कुम्भिपाकं व्रजध्रुव वर्षलक्षं वसेत् तत्र यमदूतेन ताडितः ततो भवेत् स चाण्डालो व्याधियुक्तो दरिद्रकः पातयेत् पुरुषान् सप्त पूर्वान् वै पूर्वजन्मनः इत्येवं कथितं विप्र किं भूया श्रोतुमिच्छसि नारद उवाच यत्कर्म दक्षिणाहीनं को भुङ्क्ते तत्फलं मुने पूजा विधिं दक्षिणायाः पुरा यज्ञकृतं वद नारायण उवाच कर्मणो दक्षिणस्येव कुत एव फलं मुने सदक्षिणे कर्मणि च फलमेव प्रवर्धते या या कर्मणि सामग्री बलिर्भुङ्क्ते च तां मुने बलये तत्प्रदत्तं च वामनेन पुरा मुने अश्रोत्रियं श्राद्धवस्तु चाश्राद्धं दानमेव च वृसलीपति विप्राणां पूजा द्रव्यादिकं च यत् त्विजा न कृतं यज्ञमशुचेः पूजनं च या पुरावभक्तस्य कर्म बलिर्भुङ्क्ते न संशय
दक्षिणायाश्च यद्यानं स्तोत्रं पूजाविधिक्रमम् तत्सर्वं काण्वसाखोक्तं प्रवक्ष्यामि निशामय पुरा सम्प्राप्यतां यज्ञ कर्मदक्षां च दक्षिणा नमोह तस्यारूपेण तुष्टुवे कामकातरः यज्ञ उवाच पुरा गोलोकगोपी त्वं गोपीनां प्रवरापरा राधा समा तत्सखी च श्रीकृष्ण प्रेयसी प्रिये कार्तिके पूर्णिमायां तु रासे राधा महोत्सवे आविर्भूता दक्षिणान् सात् कृष्णस्यातो हि दक्षिणा पुरा त्वं च सुशीलाख्या शीलेन शुभ शुशुभेन च कृष्ण दक्षांसवासाच्च राधा सापाच्च दक्षिणा गोलोकात् त्वं परिध्वस्ता मम भाग्यादुपस्थिता कृपां कुरु त्वमेवाद्य स्वामिनं कुरु मां प्रिये कर्तॄणां कर्मणां देवि त्वमेव फलदा सदा त्वया विना न सर्वेषां सर्वं कर्म च निष्फलम् फलशाखाविहीनश्च यथा वृक्षो महीतले त्वया विना तथा कर्म कर्तॄणां न च शोभते ब्रह्म विष्णुमहेशाच्च दिक्पालादय एव च कर्मणस्य फलं दातुं न शक्ताश्च त्वया विना कर्मरूपी स्वयं ब्रह्मा फलरूपी महेश्वर यज्ञरूपी विष्णुरहं त्वमेषां साररूपिणी फलदाता परं ब्रह्म निर्गुणः प्रकृतेः पर स्वयं कृष्णस्य भगवान् न च शक्तस्त्वया विना त्वमेव शक्तिः कान्ते मे शश्वज्जन्मनि जन्मनि सर्वकर्मणि सक्तोऽहं त्वया सह वरानने इत्युक्त्वा तत्पुनस्तस्थौ यज्ञाधिष्ठातृदेवकः तुष्टा बभूव सा देवी भेजे तं कमलाकला इदं च दक्षिणास्तोत्रं यज्ञकाले च यः पठेत् फलं च सर्वयज्ञानां लभते नात्र संशयः राजसूये वाजपेये गोमेदे नरमेदके अश्वमेधे लाङ्गले च विष्णुयज्ञे यशस्करे धनदे भूमिदे फल्गौ पुत्रेष्टौ गजमेदके लोहयज्ञे स्वर्णयज्ञे पटलव्याधिखण्डने शिवयज्ञे रुद्रयज्ञे शक्रयज्ञे च वन्दके इष्टौ वरुणयागे च कन्दुके वेरिमर्दने शुचियागे धर्मयागे रेचने पापमोचने बन्धने कर्मयागे च मणियागे सुभद्रके एतेषां च समारम्भ इदं स्तोत्रं च यः पठेत् निर्विघ्नेन च तत्कर्म साङ्गं भवति निश्चितम् इति स्तोत्रं च कथितं ध्यानं पूजाविधिं शृणु सालग्रामे घटे वापि दक्षिणां पूजयत् सुतिः लक्ष्मी दक्षांश सम्भूतं दक्षिणां कमलाकला सर्वकर्मसु दक्षायै च फलदां सर्वकर्मणां विष्णु शक्ति स्वरूपां च पूजितां वन्दितां शुभां शुद्धिदां शुद्धिरूपायै च सुशीलां शुभदां भजे ध्यात्वा नेनैव वरदां सुधिमूलेन पूजये दत्त्वा पाद्यादिकं देव्यै वेदोक्तेन च नारद ॐ श्रीं क्लीं ह्रीं दक्षिणायै स्वाहेति च विचक्षणः पूजयेद् विधिवद् भक्त्या दक्षिणां सर्वपूजिताम् इत्येवं कथितं सर्वं दक्षिणाख्यानमुत्तमम् सुखदं प्रीतिदं चैव फलदं सर्वकर्मणाम् इदं च दक्षिणाख्यानं यः शृणोति समाहितः अङ्गहीनं च तत्कर्म न भवेत् भारते भुवि अपुत्रो लभते पुत्रं निश्चितं च गुणान्वितां भार्याहीनो लभेत् भार्यां सुशीलां सुन्दरीं पराम् वरारोहां पुत्रपतिं विनीतां प्रियवादिनीं पतिव्रतां सुव्रतां च शुद्धां च कुलजां वराम् विद्याहीनो लभेद् विद्यां धनहीनो धनं लभेत् भूमिहीनो लभेत् भूमिं प्रजाहीनो लभेत् प्रजाः संकटे बन्धुविच्छेदे विपत्तौ बन्धने तथा मासमेकमिदं श्रुत्वा मुच्यते नात्र संशयः जय जय श्री ब्रह्मवैवर्त महापुराणे प्रकृतिखण्डे नारद नारायण संवादे दक्षिणोपाख्याने दक्षिणोत्पत्ति तत्पूजादिविधानं नाम 24 श्री पुराणपुरुषोत्तमार्पणमस्तु अथ 43 षष्ठी देवी का उपाख्यान प्रियव्रत राजा द्वारा कृत षष्ठी पूजा एवं स्तोत्रादि का वर्णन। नारद उवाच अनेकासां च देवीनां श्रुतमाख्यानमुत्तमम् अन्यासां चरितं ब्रह्मन् वद वेदविदाम्बर नारायण उवाच सर्वासां चरितं विप्र वेदेष्वस्ति पृथक् पृथक् पूर्वोक्तानां च देवीनां त्वं कासां श्रोतुमिच्छसि नारद उवाच षष्ठीमङ्गलचण्डी च मनसा प्रकृतेः कला तत्प्रतिमासां चरितं श्रोतुमिच्छामि तत्त्वतः नारायण उवाच षष्ठांसा प्रकृतिर्या च सा च षष्ठी प्रकीर्तिता बालकादिष्टातृ देवी विष्णुमाया च बालदा मातृकासु च विख्याता देवसेनाभिधा च सा प्राणाधिकप्रिया साध्वी स्कन्दभार्या तु सुव्रता आयुःप्रदा च बालानां धात्रीरक्षणकारिणी सततं शिशुपास्वस्था योगाद्वै सिद्धियोगिनी तस्या पूजाविधौ ब्रह्मन्नितिहासविधिं शृणु यच्छ्रुतं धर्ममुखतो सुखदं पुत्रदं परम् राजा प्रियव्रतश्चासीत् स्वायम्भुवमनोसुतः योगीन्द्रो नोद्वहेद्भार्यां तपस्या सुरतः सदा ब्रह्माज्ञया च यत्नेन कृतदारो बभूव सः। सुचिरं कृतदारश्च न लेभेतनयं मुने पुत्रेष्टियज्ञं तं चापि कारयामास कश्यपः मालिन्ये तस्य कान्ताये मुनिर्यज्ञर्चरुर्ददौ उक्त्वा चरुं च तस्याश्च सद्यो गर्भे
बभूवः ददारतं च सा देवी देवं 12 वत्सरम् ततस्तुषावसा ब्रह्मन् कुमारं कनकप्रभम् सर्वावय सम्पन्नं मृतमुत्तारलोचनम् तं दृष्ट्वा रुरुदुस्सर्वा नार्यो वै बान्धवस्त्रियः मूर्छामवापदन् माता पुत्रशोकेन सुव्रता श्मशानं च यौ राजा गृहीत्वा बालकं मुने रुरोध तत्र कान्तारे पुत्रं कृत्वा स्ववक्षसि विसृज्य बालकं राजा प्राणां त्यक्तुं समुद्यतः ज्ञानयोग्यं विसस्मार पुत्रशोकात् सुदारुणा एतस्मिन्नन्तरे तत्र विमानं च ददर्शः शुद्धस्फटिकसङ्कासं मणिराजविराजितं तेजसा ज्वलितं शश्वच्छोभितं क्षौमवाससा नानाचित्रविचित्राढ्यं पुष्पमाला विराजितं ददर्श तत्र देवीं च कमनीयां मनोहरां श्वेतचम्पकवर्णाभां रम्यसुस्थिरयौवनां ईषद्दास्य प्रसन्नास्यां रत्नभूषणभूषितां कृपामयीं योगसिद्धां भक्तानुग्रहकारिणीं दृष्ट्वा तां पुरतो राजा तुष्टाव परमादरा चकारपूजनं तस्या विहाय भुवि बालकम् पप्रच्छ राजा तां दृष्ट्वा ग्रीष्मसूर्यसमप्रभां तेजसा ज्वलितं शान्तां कान्तां स्कन्दस्य नारद प्रियव्रत उवाच का त्वं सुशोभने कान्ते कस्य कान्तासि सुव्रते कस्य कन्यावरारोहे धन्या मान्या च योषिताम् नृपेन्द्रस्य वच श्रुत्वा जगन्मङ्गलदायिनी उवाच देवसेना सा देवरक्षणकारिणी देवानां दैत्यभीतानां पुरा सेना बभूव जयं ददौ च तेभ्यश्च देवसेना च तेन सा ब्रह्मणो मानसी कन्या देवसेनाहमीश्वरी सृष्ट्वा मां मनसो दाता ददौ स्कन्दाय भूमिप मातृकासु च विख्याता स्कन्दसेना च सुव्रता विश्वे षष्ठीति विख्याता षष्ठां सा प्रकृतिर्यतः पुत्रदाहमपुत्राय प्रियस्त्रीदा प्रियाय च धनदा च दरिद्रेभ्यः कर्तृभ्यः शुभकर्मदा सुखं दुःखं भयं शोकं हर्षं मङ्गलमेव च सम्पत्तिश्च विपत्तिश्च सर्वं भवति कर्मणा कर्मणा बहुपुत्री च वंशहीनश्च कर्मणा कर्मणा च दरिद्रश्च धनाढ्यश्च स्वकर्मणा कर्मणा रूपवांश्चैव रोगे शश्वत्स्वकर्मणा कर्मणां रूपवांस्येव रोगे सस्वत्स्वकर्मणा कर्मणा मृतपुत्रश्च कर्मणा चिरजीविनः कर्मणा गुणवन्तश्च कर्मणा चाङ्गहीनकः तस्मात् कर्म परं राजन् सर्वेभ्यश्च श्रुतौ श्रुतः कर्मरूपी च भगवांस्तद्वारा फलदो हरिः इत्येवमुक्त्वा सा देवी गृहीत्वा बालकं मुने महाज्ञानेन सहसा जीवयामास लीलया राजा ददर्श तं बालं सुस्मितं कनकप्रभां देवसेना च पश्यन्तं रूपमम्बरमेव च गृहीत्वा बालकं देवी गगनं गन्तुमुद्यत पुनस्तुष्टावतां राजा शुष्ककण्ठोष्ठतालुकः नृपस्तोत्रेण सा देवी परितुष्टा बभूवः उवाच तं नृपं ब्रह्मन् वेदोक्तं कर्म निर्मितम् देवसेनोवाच त्रिषु लोकेषु राजा त्वं स्वायम्भुवमनोऽस्तुतः मम पूजां च सर्वत्र कारयित्वा स्वयं कुरु तदा दास्यामि पुत्रं ते कुलपद्मं मनोहरं सुरतं नाम विख्यातं गुणवन्तं सुपण्डितं जातिस्मरं च योगीन्द्रं नारायणपरायणं शतक्रतुकरं श्रेष्ठं क्षत्रियाणां च वन्दितं मत्तमातङ्गलक्षाणां धृतवन्तं बलं शुभम् धन्विनं गुणिनं शुद्धं विदुषां प्रियमेव च योगिनं ज्ञानिनं चैव सिद्धरूपं तपस्विनं यशस्विनं च लोकेषु दातारं सर्वसम्पदाम् इत्येवमुक्ता सा देवी तस्मै तद्बालकं ददौ राजा च तं स्विचकार तत्पूजार्थं च सुव्रत जगामदेवी स्वर्गं च दत्त्वा तस्मै शुभं वराम् आजगाम महाराज स्वगृहं हृष्टमानसः आगत्य कथयामास वृत्तान्तं पुत्रहेतुकम् तुष्टा बभूवुः सन्तुष्टा नरा नार्यश्च नारद मङ्गलं कारयामास सर्वत्र सुतहेतुकम् देवीं च पूजयामास ब्राह्मणेभ्यो धनं ददौ राजा च प्रतिमासेषु शुक्लषष्ट्या महोत्सवः षष्ट्या देव्या च यत्नेन कारयामास सर्वतः बालानां सूतिकागारे षष्ठाहे यत्नपूर्वकम् तत्पूजां कारयामास चैकविंशतिवासरे बालानां शुभकार्ये च शुभान्नप्राशने तथा सर्वत्र वर्धयामास स्वयमेव चकारः ज्ञानं पूजाविधानं च स्तोत्रं मत्तो निशामय यच्छ्रुतं धर्मवक्त्रेण कोथुमुक्तं च सुव्रत कालग्रामे घटे वात वटमूलेऽथवा मुने नित्यां पुतलिकां कृत्वा पूजयित्वा विचक्षणः षष्ठांशां प्रकृते शुद्धां सुप्रतिष्ठां च सुब्रतां सुपुत्रदां च शुभदां दयारूपां जगत्प्रशो श्वेतचम्पकवर्णाभां रत्नभूषणभूषितां पवित्ररूपां परमां देवसेनां परां भजे इति ध्यात्वा स्वशिरसि पुष्पं दद्याद्विचक्षणः पुनर्ध्यात्वा च मूलेन पूजयत् सुव्रतां सतीम् पाद्यार्घ्याचमनीयैश्च गन्धधूपप्रदीपकैः नैवेद्यैर्विविधैश्चापि फलेन च शुभेन च कर्मोहिरिं षष्ठिदेव्यै स्वाहेति विधिपूर्वकम् अष्टाक्षरं महामन्त्रं यथाशक्ति जपेन्नरः ततस्तुत्वा प्रणच्च प्रणमेद् भक्तियुक्तः समाहितः स्तोत्रं च सामवेदोक्तं धनपुत्रफलप्रदम् अष्टाक्षरं महामन्त्रं लक्षदायो जपेन्मुने सपुत्रं लभते नूनमित्याह कमलोद्भवः स्तोत्रं शृणुमुनिश्रेष्ठ सर्वेषां च शुभावः वाञ्छाप्रदं च सर्वेषां गूढं वेदे च नारद प्रियव्रत उवाच नमो देव्यै महादेव्यै
सिद्ध्यै शान्त्यै नमो नमः शुभायै देवसेनायै षष्ठीदेव्यै नमो नमः वरदायै पुत्रदायै धनदायै नमो नमः सुखदायै मोक्षदायै षष्ठीदेव्यै नमो नमः शक्ते षष्ठांशरूपायै सिद्धायै च नमो नमः मायायै सिद्धयोगिन्यै षष्ठीदेव्यै नमो नमः पारायै पारदायै च षष्ठीदेव्यै नमो नमः सारायै शारदायै च पारायै सर्वकर्मणां बालाधिष्ठातृदेव्यै च षष्ठीदेव्यै नमो नमः कल्याणदायै कल्याण्यै फलदायै च कर्मणां प्रत्यक्षायै च भक्तानां षष्ठीदेव्यै नमो नमः प्रत्यक्षायै च भक्तानां षष्ठीदेव्यै नमो नमः पूज्यायै स्कन्दकान्तायै सर्वेषां सर्वकर्मसु देवरक्षणकारिण्यै षष्ठीदेव्यै नमो नमः शुद्धसत्त्वस्वरूपायै वन्दितायै नृणां सदा हिंसा क्रोधैर्वर्जितायै षष्ठीदेव्यै नमो नमः धनं देहि प्रियां देहि पुत्रं देहि सुरेश्वरी धर्मं देहि यशो देहि षष्ठीदेव्यै नमो नमः भूमिं देहि प्रजां देहि देहि विद्यां सुपूजिते कल्याणं च जयं देहि षष्ठीदेव्यै नमो नमः देवीं च संस्तूय लेभे पुत्रं प्रियव्रतः यशस्विनं च राजेन्द्रं षष्ठीदेवी प्रसादतः षष्ठिस्तोत्रमिदं ब्रह्मन् यः शृणोति च वत्सरा पुत्रो लभते पुत्रं वरं सुचिरजीविनम् वर्षमेकं च या भक्त्या संयतेदं शृणोति च सर्वपापाद्विनिर्मुक्ता महाबन्ध्या प्रसूयते वीरपुत्रं च गुणिनं विद्यावन्तं यशस्विना सुचिरायुष्मन्तमेव षष्ठीमातृप्रसादतः काकवन्द्या च या नारी मृतापत्या च या भवेत् वर्षं श्रुत्वा लभते पुत्रं षष्ठीदेवी प्रसादतः रोगयुक्ते च बाले च पिता माता शृणोति च मासं च मुच्यते बालः षष्ठीदेवी प्रसादतः जय जय श्री ब्रह्मवैवर्त महापुराणे प्रकृतिखण्डे नारद नारायण संवादे षष्ठ्युपाख्याने षष्ठीदेव्युत्पत्ति तत्पूजा स्तोत्रादि कथनं नाम त्रिचत्वारिंशोत्सवः श्रीपुराणपुरुषोत्तमार्पणमस्तु। अथ चतुश्चत्वारिंशोऽध्यायः मंगलचंडी उपाख्यान तथा उनकी पूजा विधि ध्यान मंत्र तथा स्तोत्र का वर्णन। नारायण उवाच कथितं षष्ठ्युपाख्यानं ब्रह्मपुत्र यथागमम् देवी मंगलचण्डीया तदाख्यानं निशामय तस्याः पूजादिकं सर्वं धर्मवक्त्राच्च यच्छ्रुतम् श्रुतिसम्मतमेवेष्टं सर्वेषां विदुषामपि चण्डाया वर्तते चण्डी जागृते शत्रुमण्डले मङ्गले सूचया दक्षा मङ्गला चैव चण्डिका दुर्गायां विद्यते चण्डी मङ्गलोऽपि महीसुतः मङ्गलाविष्टदेवी या सा स्यान्मङ्गलचण्डिका मङ्गलो मनुवंशश्च सप्तद्वीपावनीपतिः तस्य पूज्याभिष्टदेवी तेन मङ्गलचण्डिका मूर्तिभेदेन सा दुर्गा मूलप्रकृतिरीश्वरी कृपारूपातिप्रत्यक्षा योषितामिष्टदेवता प्रथमे पूजिता सा च शङ्करेण पुरापरा त्रिपुरस्य वदे घोरे विष्णुना प्रेरितेन च ब्रह्मन् ब्रह्मोपदेशेन दुर्गप्रस्थे च सङ्कटे आकाशादपतिते याने रुषादैत्येन पातिते ब्रह्मा विष्णुपदिष्टश्च दुर्गां तुष्टाव शङ्करा सा च मङ्गलचण्डीयमभवद्रूपभेदतः उवास पुरतः शम्भोर्भयं नास्तीति ते प्रभो भगवान् वृषरूपश्च सर्वेशश्च बभूवः युद्धशक्तिस्वरूपाहं भविष्यामि तवाज्ञया युद्धशक्तिस्वरूपाहं भविष्यामि तदाज्ञया मयात्मना च हरिणा सहायेन वृषध्वज जहि दैत्यं च देवेश सुराणां पदघातकम् इत्युक्त्वान्तर्हिता देवी शम्भो शक्तिर्बभूवस विष्णुदत्तेन शस्त्रेण जगान तमुमापतिः मुनीन्द्रपतिते दैत्ये सर्वे देवा महर्षय तुष्टुवुः शङ्करं देवा भक्तिनम्रात्मकन्धरः सद्यः शिरसि शम्भोश्च पुष्पवृष्टिर्बभूव ब्रह्मा विष्णुश्च सन्तुष्टो ददौ तस्मै सुभाषिषम् ब्रह्म विष्णुपदिष्टश्च शुष्णातः शङ्करः शुचि पूजयामास तां शक्तिं देवीं मङ्गलचण्डिकाम् पाद्यार्घ्या च मनीयश्च बलिभिर्विविधैरपि पुष्पचन्दननैवेद्यैर्भक्त्या नानाविधिर्मुने छागैर्मेषैश्च महिषैर्गण्डैर्मायाविभिर्वरैः वस्त्रालङ्कारमाल्यैश्च पायशै पिष्टकैरपि मधुभिश्च सुधाभिश्च पक्वैर्नानाविधैः फलैः सङ्गीतैर्नर्तनैर्वाद्यैरुत्सवै कृष्णकीर्तनैः ध्यात्वा माद्यान्दिनोक्तेन ध्यानेन विधिपूर्वकम् ददौ द्रव्याणि मूलेन मन्त्रेणैव च नारद ॐ ह्रीं श्रीं क्लीं सर्वपूज्ये देवी मंगलचंडिके ऐं क्रों फट् स्वाहेत्येवं चाप्येकविंशाक्षरो मनुः पूज्यः कल्पतरुश्चैव भक्तानां सर्वकामदः दशलक्षजपेनैव मन्त्रसिद्धिर्भवेन्द्रणा मन्त्रसिद्धिर्भवेद्यस्य स विष्णुः सर्वकामदः ज्ञानं च श्रूयतां ब्रह्मन् वेदोक्तं सर्वसम्मतम् देवीं षोडशवर्षीयां रम्यां सुस्थिरयौवनां सर्वरूपगुणाढ्यां च कोमलाङ्गीं मनोहरां श्वेतचम्पकवर्णाभां चन्द्रकोटिसमप्रभां वह्निशुद्धां सुखाधानां रत्नभूषणभूषितां विप्रतिं कबरीभारं
मल्लिकामाल्यभूषिताम् बिम्बोष्ठीं सुदतिं शुद्धां सरत्पद्मनिभाननं ये शब्दास्य प्रसन्नास्यां सुनीलोत्पललोचना जगद्धात्रीं च सर्वेभ्यः सर्वसम्पदां संसारसागरे घोरे पोतरूपाम्बरां भजे संसारसागरे घोरे पोतरूपां परां भजे देव्याश्च ध्यानमित्येवं स्तवनं श्रूयतां मुने प्रयतः सङ्कटग्रस्तो येन तुष्टावसङ्करः शङ्कर उवाच रक्ष रक्ष जगन्मातर्देवि मङ्गलचण्डिके संहर्त्री विपदां रासेन् हर्षमङ्गलकारिके हर्षमङ्गलदक्षे च हर्षमङ्गलचण्डिके शुभे मङ्गलदक्षे च शुभमङ्गलचण्डिके मङ्गले मङ्गलार्हे च सर्वमङ्गलमङ्गले सतां मङ्गलदे देवी सर्वेषां मङ्गलालये पूज्या मङ्गलवारे च मङ्गलाभीष्टदेवते पूज्ये मङ्गलभूपस्य मनुवंशस्य सन्ततम् मङ्गलाधिष्ठातृदेवी मङ्गलानां च मङ्गले संसारमङ्गलाधारे मोक्षमङ्गलदायिनि सारे च मङ्गलाधारे पारे त्वं सर्वकर्मणां प्रतिमङ्गलवारे च पूज्ये त्वं मङ्गलप्रदे प्रेणानेन शम्भुश्च स्तुत्वा मङ्गलचण्डिकां प्रतिमङ्गलवारे च पूजां कृत्वा गतः शिवः देव्याश्च मङ्गलस्तोत्रं यः शृणोति समाहिता तन्मङ्गलं भवेच्छस्वन्न भवेत् तदमङ्गलम् प्रथमे पूजिता देवी शम्भुना सर्वमङ्गला द्वितीये पूजिता देवी मङ्गलेन ग्रहेण च तृतीये पूजिता भद्रा मङ्गलेन नृपेण च चतुर्थे मङ्गले वारे सुन्दरीभिश्च पूजिता पञ्चमे मङ्गलाकाङ्क्षेर्नर मङ्गलचण्डिका पञ्चमे मङ्गलाकाङ्क्षेर्नरेर्मङ्गलचण्डिका पूजिता प्रतिविश्वेषु विश्वेशैः प्रतिमा सदा ततः सर्वत्र सम्पूज्या सा बभूव सुरेश्वरी देवादिभिश्च मुनिभिर्मनुभिर्मानवैर्मुने देव्याः मङ्गलस्तोत्रं यः शृणोति समाहितः मङ्गलं भवेच्छश्वन्न भवेत् तदमङ्गला वर्धन्ते तत्पुत्रपौत्रा मङ्गलं च दिने दिने जय जय श्री ब्रह्मवैवर्त महापुराणे प्रकृतिखण्डे नारद नारायण संवादे मङ्गलचण्डिकाकोपतत्स्तोत्रादिकथनं नाम चतुश्चत्वारिंशोत्सवः श्रीपुराणपुरुषोत्तमार्पणमस्तु अथ पञ्चचत्वारिंशोऽध्यायः मनसा का उपाख्यान। मनसा के 12 नामों की व्युत्पत्ति। नारायण उवाच उक्तं द्वयोरुपाख्यानं ब्रह्मपुत्र यथागमम् श्रूयतां मनसाख्यानं यच्छ्रुतं धर्मवक्त्रतः अन्या भगवती सा च कश्यपस्य च मानसी तेनेयं मनसा देवी मनसा या च दिव्यति मनसा ध्यायते या वा परमात्मानमीश्वरम् तेन सा मनसा देवी योगिने तेन दिव्यते आत्मा रामा च सा देवी वैष्णवी सिद्धयोगिनी त्रियुगै च तपस्तप्त्वा कृष्णस्य परमात्मनः जगत्कारु शरीरं च दृष्ट्वायां क्षणमीश्वरः गोपीपतिर्नाम चक्रे जरत्कारुरिति प्रभुः वाञ्छितं च ददौ तस्य कृपया च कृपानिधिः पूजां चकारयामास चकार च पुनः स्वयं स्वर्गे च नागलोके च पृथिव्यां ब्रह्मलोकतः पुरुषं जगत्सु गौरी सा सुन्दरी स मनोहर सुन्दरी च मनोहर जगद्गौरीति विख्याता तेन सा पूजिता सती जगद्गौरीति विख्याता तेन सा पूजिता सती शिवशिष्या च सा देवी तेन शैवीति कीर्तिता विष्णुभक्तातिव रम्या वैष्णवी तेन नारद नागानां प्राणरक्षित्रे जनमे जय यज्ञके नागेश्वरीति विख्याता सा नाग भगिनी तथा विषं संहर्तुमीशा सा तेन सा विषहारिणी सिद्धं योगं हरात् प्राप तेनासौ सिद्धयोगिनी महाज्ञानं च गोप्यं च मृतसञ्जीवनी परां महाज्ञानयुतां तां च प्रवदन्ति मनीषिणः आस्तिकस्य मुनीन्द्रस्य माता सा वै तपस्विनः आस्तिकमाता विख्याता जरत्कारुरिति स्मृता प्रिया मुनिर्जगत्कारोर्मुनीन्द्रस्य महात्मनः योगिनी विश्वपूज्यस्य जरत्कारोः प्रिया ततः ॐ नमो मनसायै जरत्कारोर्जगद्गौरी मनसा सिद्धयोगिनी वैष्णवी नाग भगिनी सेवी नागेश्वरी तथा जरत्कारुप्रिया अस्तिक माता विषहरीति च महाज्ञानयुता चैव सा देवी विश्वपूजिता द्वादशेतानि नामानि पूजाकाले च यः पठेत् तस्य नागभयं नास्ति तस्य वंशोद्भवस्य च नागभीदे च शयने नागग्रस्ते च मन्दिरे नागक्षते नागदुर्गे नागवेष्टितविग्रहे इदं स्तोत्रं पठित्वा तु मुच्यते नात्र संशयः नित्यं पठेद्यस्तं दृष्ट्वा नागवर्गः पलायते 10 लक्ष जपेनैव स्तोत्रसिद्धिर्भवेन् नृणाम् स्तोत्रं सिद्धं भवेद्यस्य सविषं भोक्तुमीश्वरः नागौघं भूषणं कृत्वा स भवेन्नागवाहनः नागासनो नागतल्पो महासिद्धो भवेन्नरः जय जय श्री ब्रह्मवैवर्त महापुराणे प्रकृतिखण्डे नारद नारायण संवादे मनसोपाख्याने मनसा स्तोत्रादिकथनं नाम पञ्चचत्वारिंशोत्सवः श्रीपुराणपुरुषोत्तमार्पणमस्तु।